इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द्र शर्मा। आदौ मुख्य वार्ताः। पाकिस्ताने राष्ट्रपतिना राष्ट्रिय विधानसभायाः विघटन सम्बद्धादेशानन्तरं प्रधानमन्त्रिणः इमरान खानस्य कार्यकालः समाप्तः। सम्प्रति इमरान खानः कार्यवाहक प्रधानमन्त्री रूपेण नियुक्तीकृतः। केन्द्रीयः परिवहन मन्त्री नितिनः गडकरी गतदिने महाराष्ट्रस्य रायगढ़ जनपदे प्रायशः 15% कोटि मितात्मिकानां चतुर्णां राष्ट्रिय राजमार्ग परियोजनानां उद्घाटनं कृतवान्। वाणिज्योद्योग मन्त्री पीयूष गोयलः प्रोक्तवान् यत् विगते वित्तवर्षे भारतेन प्रायशः 400 अर्बुद अमेरिकीय डॉलर राशेः निर्यात लक्ष्यं समधिगतम्। अपि च क्रीडावार्तासु आईपीएल 20-22 इति क्रिकेट प्रतिस्पर्धायां गतरात्रौ समायोजिते द्वन्द्वे पंजाब किंग्स इति दलेन चेन्नई सुपर किंग्स इति दलं पराजितम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु। सामाजिक दूरतां परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। पाकिस्ताने राष्ट्रपतिना राष्ट्रिय विधानसभायाः विघटन सम्बद्धादेशानन्तरं प्रधानमन्त्रिणः इमरान खानस्य कार्यकालः समाप्तः। सम्प्रति इमरान खानः कार्यवाहक प्रधानमन्त्री रूपेण नियुक्तीकृतः। संविधानस्य 24-200 अनुच्छेदानुसारं कार्यवाहक प्रधानमन्त्रिणः कार्यकालः 15-दिवसपर्यन्तं भवितुं शक्नोति। सर्वकार्यस्य निर्वाचित प्रमुखरूपेण प्राप्तानाम् अधिकाराणामिव असौ न कोऽपि निर्णयः ग्रहीतुं शक्नोति। यद्यपि अत्र स्पष्टता नास्ति यत् प्रधानमन्त्री प्रधानमन्त्रीरूपेण विपक्षनेतुः रूपेण च नियुक्तीकृतो भविष्यति। गतदिने राष्ट्रिय विधानसभायाम् उपाध्यक्षेण कासिम सूरी इत्यमुना अविश्वास प्रस्तावः निरस्तीकृतः आसीत्। कथितं च यत् एषः प्रस्तावः वैदेशिक शक्तिभिः समर्थितो वर्तते। ततः राष्ट्रपतिः एट अल्वी इमरान खानस्य अनुशंसायां राष्ट्रिय विधानसभायाः विघटन सम्बद्धादेशान् प्रसारितवान्। केन्द्रीयः परिवहन मन्त्री नितिन गडकरी गतदिने महाराष्ट्रस्य रायगढ़ जनपदे प्रायशः 15% कोटि मितात्मिकानां चतुर्णां राष्ट्रिय राजमार्ग परियोजनानां उद्घाटनं कृतवान्। अत्रावसरे समायोजितं समारोहं सम्बोधयन् श्री गडकरी प्रोक्तवान् यत् मुम्बई गोवा परियोजना एका प्रमुखा राष्ट्रिय राजमार्ग परियोजना वर्तते। एवं च राजमार्ग मन्त्रालयेन एतस्याः परियोजनायाः समयबद्ध रूपेण प्रपूर्त्यर्थं विशेषं बलं प्रदत्तं वर्तते। वाणिज्योद्योग मन्त्री पीयूष गोयलः प्रोक्तवान् यत् विगते वित्तवर्षे भारतेन प्रायशः 400 अर्बुद अमेरिकीय डॉलर राशेः निर्यात लक्ष्यं समधिगतम्। ऐतिहासिकं निर्यात लक्ष्यं प्राप्ते सति नवदेहल्यां वार्ताहरान् सम्बोधयन् श्री गोयलः विज्ञापितवान् यत् एषः आत्मनिर्भर भारतस्य यात्रायां एकः महत्वपूर्णः पदक्षेपः वर्तते। असौ प्रोक्तवान् यत् एतस्य ऐतिहासिक निर्यात लक्ष्यस्य पार्श्वे देशस्य उद्यमिनां कृषकाणां राज्यसर्वकाराणां च महत्वपूर्णं योगदानं वर्तते। अन्ते च क्रीडावार्तासु आईपीएल 20-22 इति क्रिकेट प्रतिस्पर्धायां गतरात्रौ पंजाब किंग्स इति दलेन चेन्नई सुपर किंग्स इति दलं पराजितम्। मुम्बय्यां गतरात्रौ समायोजिते द्वन्द्वे पंजाब किंग्स इति दलेन 80-100 धावनांका समर्जिता। प्रत्युत्तरे चेन्नई किंग्स इति दलं 20-100 धावनांकेष् एव समाप्तम्। इति वार्ताः।